अस्मद्गुरुभ्यो नमः। काश्यपान्वयसञ्जातं शरण्यार्घ्यपदाश्रितं वैराग्यजलधिं वन्दे रङ्गरामानुजं मुनिं। श्रीवानशैलगुरुपादसरोजभृङ्ग सम्पत्कुमारसुतवेङ्कटलब्धबोधं श्रीरामतीर्थवरकास्यपरङ्गसूनं शान्तं शरण्यगुरुशेखरमाश्रयेऽहम्। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्यारात्रिः प्रभा भूतिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवित्वं विमुक्तिफलदायिनी। तान्वीक्षकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैः त्वयैतद्देवि पूरितं। कात्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगिचिन्त्यं गदाभृतः। त्वया देवि परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवतु त्वयेदानीं समेदितं। दाराः पुत्रस्तथा गारः सुहृद्धान्यधनादिकं भवत्येतत्महाभागे नित्यं त्वदीक्षणा नृणां। शरीरारोग्यमैश्वर्यम् अरिपक्षक्षजः सुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्बा जगद्व्याप्तं चराचरं। मानःकोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कळत्रं च त्यजेथा सर्वपावनी। मा पुत्रान् मा सुहृद्वर्गं मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये। सत्येन शौचसत्याभ्यां तथा शिलादिभिर्गुणैः त्यज्यन्ते ते नराः सद्यः सन्त्यक्ता ये त्वयामले। त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः धनैश्वर्यैश्च युज्यन्ते पुरुषा निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः सकुलीनः स बुद्धिमान् सशोरः स च विक्रान्तः यन्त्वन्दे विनिरीक्षसे। सद्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयितुं शक्ता गुणान् जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मां स्तवाक्षीः कदाचन।